तऽ कहि देबै सब कथी पाठ हरिः शान्तिः शान्तिः शान्तिः। श्रीशैलेशदयापात्रं धीमत्यादिगुणानहं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम्। हरिः ओं। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य धीरभवत्ताद्यः पारिषद्यः पराशरम् विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातं तपोनिधिम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच। श्रुत्वा धर्मावशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच। किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुर्मानवा शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः। किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच। जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषाशतोऽत्यदा तमेव चाचयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायं स्तुवन्नमंसंश यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखाधिको भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महान् सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मदः। यद्भक्ता पुण्डरीकाक्षं तवैरचिन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महान् ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम्। दैवतं देवतानां च भूतानां योगः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णो नाम सहस्रं मे शृणो पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि भक्ष्यामि भूतये। विष्णो नाम सहस्रस्य वेदव्यासो महांशिः छन्दोऽनुष्टुप्तथा देवो भगवान् देवकीसुतः। अमृतांशोद्भवो बीजं शक्तिर्देवकिनन्दनः। त्रिसामाहृदयं तस्य शान्त्यर्थे विनियुज्यते। विष्णुं विष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। विष्णोर्विशस्त्रां स्तोत्रमहामन्त्रस्य श्रीवेदव्यास भगवान् श्री अनुष्टुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवामृतबीजम् देवकी नन्दनः षष्ठे शक्तिः उद्भवः सोमनो देवेति परमो मन्त्रः शङ्खभृन्दकी चक्रीति नीलकम् शाङ्गन्वागदाग इत्यस्त्रम् तथाङ्गपाणरक्षोप्रतिनिधम् त्रिसामसामसामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुस्दर्शनकाल इति दिग्बन्धः श्रीविश्वरूपधि ध्यानम् श्रीमन्नारायणकङ्करिरूपे श्रीविष्णुसस्मां पाठे विनियोगः। ॐ भवाय नमः, ॐ शोभनाय तर्जनीभ्यां नमः, ॐ देवाय मध्यमाभ्यां नमः, ॐ उद्भवाय मामिकाभ्यां नमः, ॐ शोभनाय कनिष्ठिकाभ्यां नमः, ॐ देवाय करतलगर्भिष्ठाभ्यां नमः, सुहृदा सुमुखा सूक्ष्म ज्ञानाह्रियाय नमः, सहस्रमूर्धा विश्वात्मा ऐश्वर्याय सरसे स्वाहा, सहस्राशि सप्तजीवा सप्तेशिका जैव षट् त्रिसामस्सामसामीति बलाय संचायहम् रक्षोभिः निद्राभ्यां काङ्गनवागदागति वीर्यास्त्राय फल ऋतुसंस्काराभूमस्वरमुदः ध्यानम् क्षीरोदनवतप्रदेशे शुचिमणिविलचैकधैर्मभिदानाम् मालाचक्रासनस्तास्फटिकमणिनिधैर्मौक्तिकैर्वन्दिताङ्गः शुभ्रे रप्रेरतप्रेरोपरिविरजन्मुद्यपीयूषपरजैः राजन्देनः पुण्याधरिर्गताशङ्खपाणिमुकुन्दः गोपादैत्यनाभिर्व्यधस्वर्णचन्द्रसूर्यौ जनेन्द्र कर्णावासाशिरोजोर्मुदहनयस्य वासैमब्धि अन्तस्थं यस्य विश्वं सुन्दरखड्गोगोन्दरवदत्यैश्चित्रं शं संविदेतं त्रिमलोषं विष्णुमीशं नमामि। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तमकमलनयनं योगिविरधानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं वीरकौशेयवासं श्रीवत्साङ्गं कौस्तुभोर्भासिताङ्गं पुण्योपेतं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथम्। शङ्खचक्रं सकिरीटकुण्डलं सपीतवक्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिगौतमं नमामि विष्णुं शिरसा चतुर्भुजम्। कायायां पारिजातस्य हेमसिंहासनोपरि आसीनं बुधश्यामायताक्षमलङ्कृतम् चन्द्रार्णं चतुर्बाहुं श्रीवत्साङ्कितवचसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ विष्णुं विष्णुर्वषत्कारो भूतभव्यभवद्भवो भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागति अव्ययपुरुषः साक्षी चित्रज्ञोऽक्षरेव च योगो योगविधां नेता प्रधानो पुरुषेश्वरः नारसिंहभो श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वश्वस्तानुर्भूताधिर्द्रव्यया सम्भवो भावनो भरता प्रभो प्रभुरीश्वर स्वयम्भू शम्भुरादित्य पुष्कराक्षो भास्वः अनादिनिधनो दाता विधाता भागुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभो विश्वकर्मा मनुस्त्वष्टास्तविष्टास्तविरो ध्रुवः अग्राय शाश्वतः कृष्णो लोहिताक्ष मृतगणः प्रभूतस्य पवित्रं मङ्गलं परम् ईशाना प्राणदा प्राणो ज्येष्ठ श्रेष्ठ प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुरादर्शग्निरात्मा स्वेष शरणं शर्म विश्वदेता प्रजावः संवत्सरो व्यालः प्रत्ययः सर्वदर्शना अज सर्वेश्वर सिद्ध सिद्धि सर्वा सुरक्षिता वृषागतिर्मेयात्मा सर्वयोगिनिसुर असुरवसुर्मनः सत्य समात्मात्मं निदासमा अमोघ पुण्डरीकाक्ष वृषकर्मा वृषाकृते पुत्रो बहुशिराभ्रुर्विश्वयोनिशुचिस्तवा अमृत चासुरात्मानुर्वरारोह महात्मा सर्वग सर्वविद्वानो विश्वक्सेनो जनार्दनः वेदो वेदवदव्याङ्गो वेदाङ्गो वेदवित्तवे। लोकारक्ष तुराध्यक्ष धर्माध्यक्ष प्रजाग्रह चतुरात्मा चतुर्व्यूह चतुर्दंश चतुर्भुज राजष्णोर्भोजनं भोक्ता सहिष्णुर्जगदादय अनुरोगयोजेता विश्वयोनि पुनर्वसो उपेन्द्रो वामनः भ्रांशु अमोघ शुचिरुचितः अचिन्द्र सङ्गः कर्यो धिरात्मा नियमो यमः वैद्यो वैद्यसदा योगी वीरः माधवो मधो अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्य महाशक्तिर्महानिधिः अन्यस्वभूषीमात्मेयात्मा महाप्रदे महेश्वासो महीवर्ता श्रीनिवासास्ताङ्गे अनिरुद्धानन्दो गोविन्दो गोविदाम्बदे मरीचे गमनो हंस सुवर्णो भुजगोत्तमः हिरण्यनाभ सुधवा पद्मनाभ प्रजापते अमृत्यो सर्वदिक्सिंह सन्दाता सञ्जमान स्थिरः अजो अजो धर्मशमाशास्ता विश्वात्मा सुधारिः गुरुर्गुरुतमोदान सत्यसत्पराक्रमः निमिषो निमिषत्रग्री वाचस्पति हृयारति अग्निर्ग्राम्ये शिवा न्यायो नीता समीर्णः सहस्रमूर्धा विश्वात्मा सहस्राख्या सहस्रपात् आवर्तनो निवृत्तात्मा समृद्धः सम्भ्रमर्तनः अहः वाणी रणिलोधरणैधरः सुप्रसादप्रसन्नात्मा विश्वदृग्विश्वभुवो तत्कर्ता तत्प्रसादो जनो नारायणो नरः असङ्गेयो प्रणेयात्मा विशिक्षस्य शिक्षुरे सिद्धाय सिद्धसङ्कल्पा सिद्धिदा सिद्धिसाधनः वृषायै वृषभो विष्णुर्विष्परमा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभजो दर्दरो वाग्मी महेन्द्रो वसुदो नेतरो गौरनिरूपा सवे विष्टः प्रकाशनः ओजस्तेजो गिरिधरा प्रकाशात्मा प्रदामनः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करचुरिः अमृतांशोद्भो भामो शशिबिन्दो सुरेश्वरः औषधं जगदासेदो सत्यधर्मपराक्रमः भूतभव्यभवन्नादः भवनः पावनमलः कामः कामकृतकान्तः कामः कामृतप्रभो युगादिकृतियुगे अवर्गलैकमायमात्मा अदृश्यवत्तरूपस्य सहस्रचिदनन्दजे इष्टो विशिष्टशिष्टेश गन्धेन उपोर्जा क्रोधाचोदकृतकर्ता विश्वबाहुर्महीन्द्रः अच्युत प्रकृतः प्राणः प्राणितो वा समानुजा अपामन्द्रदिष्टानां मा प्रमथ प्रतिश्रुत स्कन्द स्कन्दरो दुर्यो वरदो वा युवानः वासुदेवो प्रियध्वानो राजदेव पुरन्दरः अशोक कारणाकार शूर चौर अनुकूल सदावर्ता पद्मी पद्मनिवेक्षणः पद्मनाभरविन्दाक्ष पद्मगर्भ शरीरवेद महानिर्वृद्धो वृत्तात्मा महत्तो गरुडध्वज अतुल सर्वो भीम संयज्ञो हरिहरि सर्वलक्षण लक्षण्यो लक्ष्मीवान् सुविञ्जयः विक्षरो रोहितो मालो हेतुर्रामोधरसरः महीधरो महाभागो वेगवान् विधासनः उद्भवो देव श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसाय व्यवस्थान संस्थान स्थानभो ध्रुव करणदे परमस्पष्ट दुष्ट पुष्ट शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमदां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुष प्राणः प्राणः प्रणवभृतो हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुरक्षितः ऋतुस्पर्शमहाकालः परमेश्वरी परिग्रह उग्र संवत्सरो रक्ष विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थानः समानमीजमव्यम् अर्धो महाकोश महाभोगो महाधनः अनिर्विन्नास्तरिष्टो भो धर्मयोगो महामता नक्षत्रुणेर्नक्षत्रे क्षमक्षाम समीहना यज्ञ इज्जो महेजश्च क्रतुसत्रं सदाञ्जलि सर्वदर्श निवृत्तात्मा गर्भज्ञो ज्ञानमुत्तमम् सुवृता सुमुखा सूक्ष्मा सुघोषा सुदाचरे मनोहरो चक्रोद वीरबाहुर्धारणः स्वामः सुवर्णो व्यापी नैकात्मा नैकधर्मकृत् वत्सरो वत्सरो वत्सी रत्नगर्भो धनेश्वरः धर्मकृत् धर्मे सरसक्षरमक्षरम् अभिज्ञावासहस्रांशो विधाता सकलक्षणः नमस्ते मे सत्त्वस्त सुन्नो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देववृद्गुरो उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतमृद्भोक्ता कविन्द्रो भूरिदक्षिणः सोमगोमृतभः सोम भूरसित पुरुषोत्तमः विनियोजय सत्यसन्धो दाचार्या चातुराम्बले। जीवो विनयिता साक्षी मुकुन्दो विक्रमा अम्भो विरलन्तात्मा महोदधिशयोन्दका अजो महाराजामारोजिता मृता आनन्दो नन्दनो नन्द सप्तधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मे धनीपति श्रीपदस्त्रिदशादज्ञ महाशृङ्गज्ञान्ते महावराहो गोविन्द सुषेण गणकाङ्गदे गुह्यो कवीरो गहनो भक्तश्चक्रकदाधरः वेदासाङ्गोजितकृष्ण दृढशङ्कसुनोच्युत वरुणो वारुणो वृक्ष पुष्कराक्ष महामनाः भगवान् भगवान् वनमालि भलाय आदित्यो ज्योतिरादित्य सहिष्णु गतिसत्तमः बृहन्वान्परशो दारुणोदरविनप्तल दिविस्पि सर्वदृग्व्यासो वाचस्पतिर्योनिजः साम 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 निर्मामं भिषजं विष सन्न्यासक्षमा शान्तो निष्ठा शान्तिपरायणम् सुमासा शान्ता षष्ठा कुमुद कूलीशः रोहितो गोपतिर्गोप्ता वृषभाग्यो वृषप्रियः अनिर्वर्ते निवृत्तात्मा संक्षेपाभ्यमुपच्छिव श्रीवत्सलक्षा श्रीवास श्रीपदे श्रीपदाम्बरः श्रीध श्रीश श्रीनिवास श्रीनिधि श्रीविभावना श्रीधर श्रीकया श्रेय श्रीमान् लोकत्रयाश्रयः स्वच्छाशून्यष्टानन्द मन्दिरजो दुर्गणेश्वरः उचितात्मा विधेयात्मा सत्योत्तिष्ठन् संशयः उदीर्ण सर्वतश्चक्षुरणीशा भूषयो भूषणो भूतिरशोकः शोकनाशनः अर्चिष्मान् अर्चितकम्बो शोधनः अनिवृत्तो प्रतिरथः प्रद्युम्नो बुद्धिविक्रमः कारणेमिनिहावीर शूर चौरिर्जनेश्वरः त्रिलोकात्मा त्रिलोकेश केशभज्य हरि कामदेवः कामबालः कामी कान्तरागमः आनर्यस्वपुर्विष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मन्द्रो ब्रह्मदुर्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्रामणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महासमो महाकर्मा महातेजा महोरगः महास्तर महायज्ञ महायज्ञ महाभिः सव्यास्तवप्रियः स्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्णः पुरैता पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसु वसुमनाहरिः सत्पति सत्पति सद्दा सद्भूति सत्परायणः शूरसेनो यदु श्रेष्ठ सन्निवास सूयामुनः भूतावासो वासुदेवः सर्वासु नियोगः दर्भः दर्पदो दृप्तो दुर्धरोधाभिराजितः विश्वमूर्तिर्महामूर्तिः वित्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तागतमूर्तिसुदानः एकोनैकासवासास्यं यत्तत्पदमनुत्तमम् लोकबन्धुरलोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गचन्दनाङ्गदे वीरा विष्णुशून्यो निदाशीरजलच्चला अमानि मानवो मानो लोकस्वामी त्रिलोकदे सुमेधा मेधजोधन्य सत्यमेधाधराधरः तेजो वृषो दीर्घरः सर्वशस्त्रपिताम्बरः भद्रः निग्रहो वज्रो नैकशृङ्गो भराग्रजा चतुर्मूर्ते चतुर्बाहो चतुर्व्यूहः चतुर्गति चतुरात्मा चतुर्भावश्चतुर्वेदविदेकवा समामरतो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुराभासो दुरार्यः सुराजो लोकसारङ्ग सुतन्तु स्तन्तु वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुन्दर सुन्दो रत्ननाम सुलोचनः अर्को वाससने शृङ्गी जयन्त कविजय् सुवर्णबिन्दो रक्षोभ्य सर्वभागीश्वरेश्वरा महापद महागर्ग महाभूतो महानिः कुमुदा सुन्दरा सुन्द भर्जन्यः बाह्मणिला अमृतां सोमर्गभो सर्वज्ञ सर्वतोमुदा सुलभ सुहृदा सिद्ध शत्रुजिच्छद्रामणः यक्रोधो सुन्दरो स्वस्त चाणूराङ्गनिषूदनः सहस्राक्षी सप्तजीवा सप्तैरा सप्तवाहनः अमूर्तिरनिधो जिन्दो भयकृतभयनाशनः अनुर्भयकृशस्थूल गुणभृङ्गिर्गुणो महान् अद्रदा स्वद्रदा स्वास्य ब्राह्मंशो वंशवर्धनः भारभृतो योगी योगीश सर्वदान्तः आश्रमाश्रमः क्षामा गुणो वा युवानः धरो धरो वेदो गन्धो धमिदानः अपराजिता समतो नियन्तार्यमोयमः सत्त्वमान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्राय प्रियारोह। प्रीतिवर्णना ध्याय सकतिर्ज्योति सुरुचिर्हुर्भुग्भिव कबीर्विरोचना सूर्या सवितारविलोचना अनन्तोद्भुग्भोग्रासुरोने अनिर्विण्णसहामंशो लोकाधिष्ठानमद्भुता सनातनाधनसमः कपिलभ्यः स्वस्तिदा स्वस्ति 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 भुक् स्वस्ति दक्षिणः अरौद्रकुण्डली चक्रेर्वित्तं न्यूरुशासनः शब्दादिद शब्दसाक्षीर सर्वैकरः अक्रूरवेशनो दक्षो दक्षिणा क्षमरामरः नित्यक्रमाविधवय पुण्यश्रवणकीर्तनः उत्तारो दुष्कृतिः पुण्यो दुष्टप्रणाशनः वीरारत्नासिन्ध जीवनामयवसुदा अनन्तरोगो नन्द श्री यदमन्योर्भयावः चतुरस्रोतवीरात्मा विदुषो व्याधिशो दिशा अनावेर्भूर्भुवो लक्ष्मी सुविरो रुचिराङ्गः जन्मो जनजनमादि भीमो भीमवरात्मः आहानि योदाता पुष्पः च प्रजाकरः ऊर्ध्वः सद्राचारः मानदः प्रणवापणः समानं प्राणलीया प्राणमुद्राणहीनः सत्यं तत्त्वदेजात्मा जन्म मृत्युजरादिगा भूर्भुवः स्वस्तरुस्तार सविता प्रविरामः यज्ञो यजपतिर्यज्ञा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यजकृति यज्ञभुक् यज्ञसाधना यज्ञाङ्गकृत्यज्ञगुह्यमन्नमन्नादेव च आत्मयो निशं जातो वैखाना सामगायना देवकी नन्दन स्रष्टा श्रीदीश पापनाशनः शङ्खभृन्नन्दकी चक्रे शाङ्गधन्वाधराधरा तथान्नपाणि रक्षोभ्य सर्वग्रहणायुध शङ्खभृन्नन्दकी चक्रे शाङ्गधन्वाधराधरा तथान्नपाणि रक्षोभ्य सर्वग्रहणायुध श्रीसहस्रणाय ॐ नमः वनमालिकधीशाङ्गी शङ्खी चक्रे जलन्दकी श्रीमान्नारायणो विष्णु वासुदेवो विरक्षतो वनमालिकधीशाङ्गी शङ्खी चक्रे जलन्दकी श्रीमान् नारायणो विष्णु वासुदेवो विरक्षतो श्रीवासुदेवो विरक्षतो ॐ नमः इतीदं गीतनीयस्य केशवस्य महात्मनः नाम्नां भद्रं विद्यानामशेषेण प्रकीर्तितम् य इदं शृणुयान् नित्यं यश्चापि परगीतयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुद्रेह च मानवः वेदान्ततो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैशोधनसमृद्ध जातूत्रश्रमवाप्नुयात् धर्माथे प्राप्यात् धर्मम् अर्थापि चापमाप्नुयात् कामान् वाप्नुयात् स्वामी प्रजापि चाप्नुयात् प्रजा भक्तिमान् यस्तदोधाय सुशिष्टद्गणमानक भद्रं वासुदेवस्य नाम्नां एतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं व्याधिप्राधानमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् मा भयं क्वचिदाप्नोति वीर्यं तेजश्चमिन्द्रे अवत्यरोगोऽधिमान् बलरूपगुणान्वितः रोगातो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्थो मुच्येतापन्मयापदः दुर्गान्नतीतरत्यागो पुरुष पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाख्यो मर्त्यो वासुदेव परायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैव भजायते इमं श्रद्धा भक्तिसमन्वितः युज्येतात्मसुरक्षान्ते श्री स्मृतिकीर्तवी न क्रोधो न च मात्सर्यं लोभो नाशुभामति भवन्तगत पुण्यानां भक्तानां पुरुषोत्तमे गौ सच्चन्द्रागनक्षत्रं बन्धुशोभुर्मागति वासुदेव स वीरेण पितृदानि महात्मनः असुरासुरगन्धर्वं शत्रुरगराक्षसम् जगद्वशेव तदेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं गति वासुदेवात्मकाम्याहो क्षेत्रं क्षेत्रज एव च सर्वागमानमाचार प्रथमं परिकल्पितः आचार प्रभवो धर्मो धर्मस्य प्रभुरक्षित ऋषय पितर देवा महाभूतानि धातव जङ्गमाङ्गमञ्चेदं जगन्नारायणोद्भवम् योगज्ञानदासाङ्ख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दन एको विष्णुर्महद्भूतं बृहद्भूतानि च। त्रिल्लोकान् व्यापभूतात्मा भुङ्क्ते विश्वभुगव्यय इममस्तवं भगवतो विष्णोर्व्यासेन कीर्तम् पठेत्यै चेत् पुरुष श्रेयप्राप्तिं सुखानि च विश्वेश्वरमजं देवं जगता भवाप्ययम् भजन्ति ये पुष्कराक्षं नो ते यान्ति पराभवम् नो ते यान्ति पराभवम्। ॐ नमः। अर्जुन उवाच पद्मपत्रे विशाला च पद्मनाभसुरोत्तमा भक्तानामनुरक्तानां राजा भवति नागना। श्रीभगवान् उवाच यो मामाकारुण्यागच्छति पाण्डवा सोऽहमेकेन श्लोकेन श्रुतिरेव न संशयः श्रुतिरेव न संशयः। ॐ नमः। वासुनाथ वासुदेवस्य वासुदन्ते जगत्त्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुते। ॐ नमः। पार्वत्युवाच तेनोपायेन लघुना विष्णो नाम सहस्रकम् पठ्यते पण्डितं नित्यं श्रोतुमिच्छाम्यहं। श्रीश्वरुवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम मनोरमे। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम मनोरमे। श्रीराम नाम मनोरमे। ॐ नमः। ब्रह्मोवाच नमो स्मरन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरवाहे सहस्रनामे पुरुषाय शाश्वते सहस्रकोटियुगधारणे नमः सहस्रकोटियुगधारणे नमः। ॐ नमः। सञ्जय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा भूतिर्मतिर्मम। श्रीभगवान् उवाच अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे। आर्ताभिषण्णाभिलाषभीता घोरेषु चक्रासुवर्धमाना सङ्कीर्तनारायणमात्रम् विमोक्तदुःखा सुखिनो भवन्तु। आर्ताभिषण्णाभिलाषभीता घोरेषु चक्रासुवर्धमाना सङ्कीर्तनारायण सहस्रमात्रम् विमोक्तदुःखा सुखिनो भवन्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। ॐ विष्णवे नमः विष्णवे नमः विष्णवे नमः। तुलसी पद्रेन्द्रेशो भा।